ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। प्रकरणस्यास्य तत्र ठञ्विधिप्रकरणम् अस्माभिः गतपाठे परिसमापितं। तत्र ठञ्विधिप्रकरणस्य अन्तिमः द्वितीयः च पाठः गतपाठः आसीत्। तस्मिन् पाठे अस्माभिः विशाखाषाढः दण्मन्थदण्डयोः इत्यत्र उदाहरणे साधिते सूत्रार्थविचारस्तु विगते पाठे कृतः आसीत्। तत्र विशाखः प्रयोजनमस्येति वैशाखः मन्थः, आषाढः प्रयोजनमस्येति आषाढो मन्थः इति उदाहरणद्वयं साधितं। ततः चूडादिभ्य उपसङ्ख्यानम् इति वार्तिकं पठितं। चूडाप्रयोजनमस्येति चौडं, श्रद्धाप्रयोजनमस्येति श्राद्धम् इति उदाहरणद्वयम् एतस्य वार्तिकस्यापि साधितं। ततः अनन्तरं तत्र अनुप्रवचनादिभ्यश्चः इति सूत्रं पठितं। तत्र अनुप्रवचनादिगणे पठितेभ्यः शब्देभ्यः च प्रत्ययः भवति प्रयोजनमस्य इत्यस्मिन् अर्थे, अतः तदस्य प्रयोजनमित्यस्मिन् अर्थे। ततः अनुप्रवचनं प्रयोजनम् अनुप्रवचनीयम् इति उदाहरणं तत्र अस्माभिः साधितं। तत्र उपनयनकर्माङ्गभूतं कर्म अनुप्रवचनं भवति इति व्याख्यात्रा अस्माकं कृते तस्य अर्थोऽपि बोधितः। ततः परं समापनात् सपूर्वपदात् इति सूत्रं पठितं। तस्य च व्याकरणसमापनं प्रयोजनम् अस्येति व्याकरणसमापनीयः इति उदाहरणं दृष्टं। ततः परं तत्र ऐकागारिकटचौरे इति सूत्रं पठितं। तत्र ऐकागारिकट् इति शब्दः टित् शब्दः निपात्यते सूत्रे, तस्य ऐकागारिक इत्येव अवशिष्यते। तत्र एकम् असहायम् अगारं प्रयोजनम् अस्य इत्यस्मिन् अर्थे तादृश मुमुशिशोः अथवा तादृशः मुमुशिशुः तत्र ऐकागारिकः भवति, यस्य प्रयोजनं तत्र एकम् असहायं गृहं, नाम एकान्ते विद्यमानं गृहमेव भवति। अन्ये जनाः तत्र द्रष्टुं गृहीतुं यथा न शक्नुवन्ति कर्म कुर्वन्तं। ततश्च अन्तिमं सूत्रम् अस्य प्रकरणस्य अस्माभिः पठितम् आकालिकडाद्यन्तवचने। एतेन आकालिकट् इति शब्दः निपातितः। तस्य आकालिक इति शब्दः भवति, परन्तु विशिष्टे अर्थे इदं निपातनं कृतं। तत्र च उक्तं यत् समानकालौ आद्यन्तौ यस्य सः आकालिकः भवति, तदनन्तरं समानकालस्य आकालः आदेशः इति भवति। एवं खलु? कालिक इकट् इति प्रत्ययोऽपि भवति, तस्य इक इति अवशिष्यते। तदनन्तरम् आश्विनाशी इत्यर्थः इत्यपि उक्तं। ततः पूर्वदिने मध्याह्नादौ उत्पद्ये दिनान्तरे तत्रैव नश्वरः इति तस्य अर्थः अपि स्फुटीकृतः। तदनन्तरं प्रकरणस्य अन्ते वार्तिकम् अस्माभिः पठितम् आकालाट्ठंश्च इति। आकालिका विद्युत् इति तत्र उक्तं। ततः अस्य प्रकरणस्य अस्माभिः समापनं कृतम्। इदञ्च अयञ्च द्वितीयः पाठः ठञ्विधिप्रकरणस्य प्रवृत्तः। अधुना तावत् अग्रिमं प्रकरणम् अस्माभिः आरभ्यते। अग्रिमं प्रकरणं भवति, तस्य आरम्भं ग्रन्थकारः इत्थं कुर्वन् वर्तते। अथ तद्धितेषु भावकर्मार्थाः इति। भावकर्मार्थप्रत्ययाः उच्यन्ते अत्र। तत्र प्रथमं सूत्रं भवति। सूत्रमपि पठ्यते, परन्तु प्रकृते
ये प्रत्ययाः अस्माभिः पठिष्यन्ते ते प्रत्ययाः तत्र भावार्थे कर्मार्थे वा विधास्यन्ते, तेषाम् अस्माभिः अग्रे पठनं करिष्यते। प्रकृते त्वतलोः नाम त्व अपि च तल् इत्यनयोः प्रत्ययोः अधिकारः भवति। सोऽपि अस्माभिः अधिकारः अथवा तस्य अधिकारविषये अपि अस्माभिः अग्रे पठिष्यते। तत्र अधुना तावत् अस्य भावकर्मार्थप्रकरणस्य तद्धितेषु भावकर्मार्थप्रकरणस्य प्रथमः एषः पाठः तत्र भवति आरब्धः। तत्र प्रथमम् इदं सूत्रं, यद्यपि अष्टाध्याय्यां तु गतसूत्रं यदस्माभिः पठितं गतसूत्रस्य प्रकरणस्य अन्ते आकालिगडाद्यन्तवचने इति, साक्षात् ततः अग्रिमं सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते। तेन तुल्यं क्रिया चेद्वतिः इति सूत्रे पदपरिचयः आदौ अस्माभिः प्राप्तव्यः। सूत्रे तेन इति प्रथमं पदं वर्तते। तच्छब्दस्य तृतीयाविभक्तेः एकवचनान्तं वर्तते। तदनन्तरं तुल्यम् इति द्वितीयं पदं वर्तते। इदं पदं प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। क्रिया इति अग्रिमं पदं प्रथमान्तं भवति। चेत् इति अव्ययपदं भवति। वतिः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः समर्थानां प्रथमाद्वा एते अधिकाराः लभ्यन्ते। व्याख्याता किं कथयति तत् पश्यामः। अथ भावकर्मार्थाः निरूप्यन्ते। भावकर्मार्थाः के? प्रत्ययाः इति भावः। नाम भावः कर्म इत्येवं रीत्या अर्थः वर्तते। येषां प्रत्ययानां ते भावकर्मार्थाः प्रत्ययाः इति भावः। समीचीनं। ततः तेन तुल्यं क्रिया चेद्वति इत्युक्त्वा अग्रे व्याख्याता कथयति तुल्या क्रिया इत्यस्य विशेषणं, तुल्यम् इति क्रिया इत्यस्य विशेषणम् इति। नाम सूत्रस्य विषये इदमुच्यमानं वर्तते। तुल्यम् इति क्रिया इत्यस्य विशेषणं भवति तत्पदम् इति भावः। सम्यक्। अग्रे उच्यते सामान्याभिप्रायं नपुंसकम् इति। प्रकृते सामान्य नपुंसकमिति पूर्वं पठितं श्रुतं च किल, तद्वत् सामान्याभिप्रायम् आदाय अत्र नपुंसकलिङ्गम् उक्तं वर्तते। अत्र तुल्यमिति नपुंसकलिङ्गे, क्रिया इति तु स्त्रीलिङ्गे इति न भ्रमितव्यं। यतः सामान्यतया नपुंसकलिङ्गे अपि तत्र विशेषणत्वेन प्रयुज्यते, अतः क्रियाविशेषणमिदम् इति वक्तुं शक्यते। क्रिया इति पदस्य विशेषणं तु अस्ति एव। सम्यक् कथयति अग्रे सूत्रार्थं कथयन् अस्ति। तृतीयान्तात् तुल्यम् इत्यस्मिन् अर्थे, नाम तेन तुल्यम् इत्यस्मिन् अर्थे तृतीयान्तात् इति अर्थः कुतः लभ्यते? तेन इत्यस्मात्। इत्यस्मिन् अर्थे वतिप्रत्ययः स्यात्। वतिरिति प्रत्ययो भवति, एवं खलु? तस्य वत् इत्येव अवशेषः भवति। कथयति अग्रे यत्तुल्यं सा चेत्, नाम सूत्रार्थः पूर्णः न जातः अस्ति। तृतीयान्तात् तुल्यम् इत्यस्मिन् अर्थे स्त्रीप्रत्ययः स्यात् इत्युक्तं खलु। अग्रे कथयति यत्तुल्यं सा चेत् क्रिया इत्यर्थः। नाम समानं यद् वर्तते, तथा समाना या वर्तते सा यदि क्रिया भवति तर्हि तेन तुल्यं, नाम केन तुल्यं, येन तुल्यं, येन तुल्यता वर्तते, तयोः द्वयोः अपि
समाना क्रिया स्यात् इति भावः। उदाहरणे इतोपि विषयः स्फुटः भविष्यति। अग्रे कथयति तुल्या क्रिया इत्यर्थे वतिः स्यादिति यावत् इति। तुल्या क्रिया इत्यस्मिन् अर्थे वतिप्रत्ययो भवति इत्यर्थः इति सरलतया इतोपि प्रकारान्तरेण सूत्रार्थः उच्यमानः अस्ति इति भावः। सम्यक् उदाहरणं प्रस्तूयते। ब्राह्मणेन तुल्यं ब्राह्मणवदधीते इति। वा न वा? ब्राह्मणवत् इति उदाहरणमस्ति, तदेव कथयन्नस्ति व्याख्याता। अत्र ब्राह्मणवत् इत्युदाहरणं कथयति ब्राह्मणेन तुल्यम् अधीते इति विग्रहवाक्यं। वा न वा? कथयति अत्र ब्राह्मणशब्देन ब्राह्मणकर्तृकाध्ययनं लक्ष्यते। ब्राह्मणेन यदध्ययनं क्रियते अथवा यस्य अध्ययनस्य ब्राह्मणः कर्ता वर्तते तादृशः ब्राह्मणः अत्र विवक्ष्यते, लक्ष्यते। कथयति ब्राह्मणकर्तृकाध्ययनतुल्यं नाम ब्राह्मणकर्तृकं यदध्ययनं वर्तते, ब्राह्मणः कर्ता यस्य अध्ययनस्य, एवं खलु? ब्राह्मणकर्तृकाध्ययनतुल्यं क्षत्रिकाध्ययनम् इति बोधः। नाम कोऽर्थः? उदाहरणस्य बोधः, अर्थः कः ज्ञायते? नाम यथा ब्राह्मणः अधीते तद्वदयं क्षत्रियः अपि अधीते। क्रियायाः तौल्यम् अत्र वर्तते, क्रियायाः तुल्यता, समानता, तेन तुल्यं क्रिया इत्युक्तम्। सम्यक् इति बोधः, नाम इति अर्थः ज्ञायते इति। व्याख्याता कथयति गुणतुल्य इति। मूले पश्यन्तु, क्रिया चेत् इति किम् इति मूले दलप्रयोजनं पृच्छ्यमानं वर्तते। क्रिया चेत् इति किम्? तत्र कथयति गुणतुल्ये महाभूत्। नाम क्रियातुल्या चेदेव वत्प्रत्ययः तृतीयान्तात्। वतिप्रत्ययः, वत् इत्यस्य वत् अवशिष्यते इति मया पूर्वमुक्तमेव। गुणः यदि तुल्यतां भजते तर्हि तु अयं प्रत्ययः न इति भावः। सम्यक्। तर्हि तत्र कथयति द्रव्यतुल्येऽपि इति बोध्यं। नाम गुणतुल्यमाभूत् इत्युक्तं खलु? व्याख्याता कथयति द्रव्यतुल्येऽपि बोध्यम् इति। गुणतुल्यस्य तु उदाहरणं मूले दत्तं, पश्यन्तु। पुत्रेण तुल्यः स्थूलः, एवं खलु? अत्र पुत्रवत् इति वक्तुं न शक्यते। यथा गत उदाहरणे ब्राह्मणेन तुल्यं ब्राह्मणवत् अधीते, तत्र क्रियायाः साम्यम् अस्ति। अतः प्रकृते स्थूलः कश्चन गुणः वर्तते, स्थूलः कश्चन गुणः वर्तते इति कृत्वा तत्र पुत्रेण तुल्यः स्थूलः पुत्रवत् इति वक्तुं न शक्यते। पुत्रवत् स्थूलः इति वक्तुं न शक्यते। कुतः? क्रिययोः साम्य प्रसङ्गः अत्र नास्ति, अत्र गुणयोः साम्यप्रसङ्गः वर्तते, गुणयोः तुल्यप्रसङ्गः अत्र वर्तते। अग्रे व्याख्याता इतोपि योजयन् अस्ति द्रव्यतुल्येऽपि इति बोध्यं। क्रियातुल्ये एव वत् प्रत्ययः, न तु गुणतुल्ये न च द्रव्यतुल्ये। तस्य उदाहरणं यच्छन् अस्ति। किं प्रत्युदाहरणं किं? तेन चैत्रेण तुल्यः धनी देवदत्तः इत्यादौ न भवति। चैत्रेण तुल्यः धनी देवदत्तः चैत्रवत् इत्यादौ अपि तत्र द्रव्यतुल्यत्वे सति धनाख्यं यद्द्रव्यं तत्तुल्यता अत्र वर्तते, न तु क्रियातुल्यता, न तु क्रियातुल्यत्वम् अत्र वर्तते। एवं खलु? अतः वतिप्रत्ययः क्रिययोः तुल्ययोः
सत्योः एव भवति, नान्यथा। सम्यक्। अग्रे व्याख्याता कथयन् अस्ति, अयम् एवं न तद्वत्, अयम् एवं न तद्वत् इत्यादौ वतेः साधुत्वार्थम् आह। साधुत्वार्थम् आह इति क्रियापदं प्रयुञ्जते वृद्धाः, नाम एतद् व्याख्यातुः अतिरिक्तम् अनुसन्धानम्। अयम् एवं न तद्वत्, अयं यः वर्तते सः एवं न, कथं न, तद्वत् न। तर्हि अत्र एतादृशवाक्येषु कथं क्रियासाम्यम्? एतावती एव वाक्ये श्रुते सति क्रिया न खलु ज्ञायमाना वर्तते। तर्हि तत्र वृद्धाः किं कुर्वन्ति? आह, आह नाम वदति, कथयति इति क्रियापदं प्रयुञ्जते वृद्धाः, नाम आह इति क्रियापदं पुरस्कृत्य प्रयोगं वृद्धाः तत्र कुर्वन्ति इति भावः। समीचीनम्। एवं किल? इति प्रकृते अपि, प्रकृते तद्वत् इत्यस्य साधुत्वस्य प्रकारः उक्तः अस्ति। यद्यपि मूले अयं विचारः नास्ति, तथापि व्याख्यात्रा उक्तः। ततः प्रकृते अस्मिन् सूत्रे तावत् एतावान् एव विशेषः। अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। अग्रे सूत्रं वर्तते तत्र तस्येव इति। सूत्रे तत्र इति सप्तम्यन्तं पदं भवति, क्षन्तव्यः, अव्ययपदं भवति तत् तत्र इति। तत्र सप्तम्यर्थे तर्ल् इति प्रत्ययः कृतः भवति। ततश्च तस्य इति तच्छब्दस्य षष्ठीविभक्तेः एकवचनान्तं पदं भवति। एव इति अव्ययपदं भवति। सम्यक्। अग्रे कथयति, तत्र नैव एव इति नास्ति, क्षन्तव्यः, इव इति अस्ति अन्तिमं पदं, तद् अव्ययपदं भवति। तत्र तस्य इव, इव इति तु तत्र सादृश्यद्योतकम् अव्ययं भवति। प्रकृते तेन तुल्यं क्रिया चेत् वति इत्यस्मात् वति इत्यनुवर्तते। ततश्च प्रत्ययः परश्च म्याप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा, एते च अधिकाराः अत्र अनुवर्तन्ते। मूले साक्षात् उदाहरणम् उक्तं, व्याख्याता तत्र सूत्रार्थं कथयन् अस्ति। कथयति तत्र इव इति, तस्य इव इति च अर्थे, अत्र अर्थद्वयमस्ति। इव इत्यस्य उभाभ्यां सह योगः अवगन्तव्यः। उभाभ्यां नाम काभ्यां? तत्र इत्यनेन सह अपि, तस्य इत्यनेन सह अपि। तत्र इव, तस्य इव, एवं खलु? कथयति तत्र इव इति, तस्य इव इति च अर्थे सप्तम्यन्तात् षष्ठ्यन्तात् च, सप्तम्यन्तात् इति अर्थः कुतः आगतः? तत्र इत्यस्मात् आगतः। तस्य षष्ठ्यन्तात् इति अर्थः कुतः आगतः? तस्य इत्यस्मात् आगतः। वा न वा? षष्ठ्यन्तात् च वतिः स्यात् इत्यर्थः, वतिप्रत्ययः भवति इति भावः। कथयति अतृतीयान्तार्थ आरम्भः इति। नाम अतृतीयान्तादपि, अर्थात् सप्तम्यन्तात् षष्ठ्यन्तात् चापि प्रत्ययः भवतु, एतदर्थम् अस्य आरम्भः कृतः वर्तते। कथयति अस्मादेव निर्देशात् इव शब्दयोगे षष्ठ्यर्थे सप्तमी इति भाव्यं, सप्तमी अपि इति भाव्यम् इति।
एवं खलु। इव शब्दयोगे षष्ठ्यर्थे सप्तमी अपि, षष्ठ्यर्थे सप्तमी विभक्तिः अपि भवति इति भाष्यम्, इति भाष्ये उक्तं वर्तते। षष्ठ्यर्थे सप्तमी कस्मिन् उदाहरणे कथं च किमर्थम् अपेक्षिता इति अग्रे उदाहरणेषु स्फुटीभविष्यति। सद्यः तु सूत्रार्थः यः कृतः तमेव बुद्धौ स्थापयामः। तत्र इव इति, तस्य इव इति च अर्थे सप्तम्यन्तात् षष्ठ्यन्तात् च वतिः स्यात्, नाम वतिप्रत्ययो भवति इति अर्थः अस्ति। सम्यक्। अग्रे कथयति, अत्र क्रिया चेदिति नानुवर्तते इति। गतसूत्रात् क्रिया चेत् इत्यनयोः अनुवर्तनं न भवति, तेन इत्यपि नानुवर्तते इति अभिप्रेत्य उदाहरति, नाम सूत्रस्य उदाहरणं कथयति। किं कथयति? मथुरायाम् इव मथुरावत् सृघ्ने प्राकारः, मूले मधुरायाम् इति दृश्यते, तवर्गचतुर्थः मध्ये दृश्यते मधुरायां। वस्तुतः मधुरा नास्ति नगरी, नगरी तु मथुरा अस्ति। वयं तत्त्वबोधिनीं पश्यामः चेत् तत्र मथुरा इत्येव पाठः वर्तते, पुस्तकान्तरेषु अपि मथुरा इत्येव पाठः दृश्यमानः वर्तते। मधुरा इति पाठस्तु न युज्यते। अस्तु, मधुरा यद्यपि शब्दः साधयितुं शक्यते, परन्तु मथुरा इति प्रसिद्धिः वर्तते, एवं किल? तर्हि किं कथयति? मथुरायाम् इव प्रकारः, मथुरायाम् इव मथुरावत् सृघ्ने प्राकारः इति। तत्र इव इत्यस्मिन् अर्थे खलु अत्र वत् प्रत्ययः क्रियमाणः वर्तते। अपि च वत् प्रत्ययान्तानाम् अव्ययं भवति इत्यपि वयं जानीमः। अव्ययत्वं भवति केन? तद्धितश्च सर्वविभक्तिः। अतः गतसूत्रे अपि ब्राह्मणवत्, एवं खलु, इत्यादीनि इति यद्रूपं साधितं तत्र विभक्तिः उत्पद्यते, सुप्रत्ययः आयाति, परन्तु अव्ययादाप् सुपः इत्यनेन तस्य लुग् भवति, अव्ययं तत्। अतः तद्धितश्च सर्वविभक्तिः इति च अव्ययप्रकरणे अस्माभिः पठितं। सम्यक्। कथयति? मथुरायामेव मथुरावत् सृघ्ने प्राकारः। तर्हि पश्यन्तु, अत्र तत्र इव, तर्हि तत्र इत्यनेन सप्तम्यन्तस्य निर्देशः भवति। यथा मथुरायाम् इव, नाम मथुरानगर्यां यथा प्राकारः, नाम तत्र प्रासादविशेषः, राजगृहविशेषः, नाम यथा मथुरायां वर्तते तद्वत् सृघ्नेऽपि वर्तते इति भावः। अतः मथुरावत् सृघ्ने प्राकारः वर्तते इति तत्र तस्यैव इत्यनेन अत्र वतिप्रत्ययः अवगन्तव्यः। तत्र इव इत्यस्मिन् अर्थे। सम्यक्। अग्रे तस्य इव इत्यस्मिन् अर्थे उदाहरणं यच्छनस्ति। आदौ व्याख्याता किं कथयति पश्यामः। अत्र मथुरायाम् इव इति नाधिकरणसप्तमी, नाम एषा अधिकरणसप्तमी नास्ति, एवं वा? तर्हि कीदृशी सप्तमी अस्ति? कथयति? तथा सति विद्यमानेति, विद्यमाना इति क्रियापदसापेक्षतया असामर्थ्यात्। तर्हि एवं वक्तव्यं स्यात्। मथुरायाम् इव विद्यमानः मथुरावत् सृघ्ने प्राकारः, नाम मथुरायां यथा विद्यते प्राकारः तद्वत् सृघ्ने अपि वर्तते इति विद्यमानक्रियायाः अत्र अपेक्षा भवेत्, तेन असामर्थ्यं च भवेत्। तर्हि विद्यमानशब्दात् वत् प्रत्ययः कर्तव्यः वा, अथवा मथुराशब्दात् वतिप्रत्ययः कर्तव्यः वा इति एतादृश असामर्थ्यं तत्र जायेत। अतः प्रकृते अधिकरणे सप्तमी नास्ति। कथयति अग्रे, अतएव अस्मादेव सूत्रनिर्देशात् इव शब्दयोगे षष्ठ्यर्थे सप्तमी इति भाष्यं संगच्छते। वस्तुतः षष्ठ्यर्थे सप्तमी अस्ति एषा। क्व? तत्र इति। तस्मात् मथुरायाम् इति या सप्तमी श्रूयमाणा वर्तते सा सप्तमी षष्ठ्यर्थे सप्तमी वर्तते, एवं खलु?
अर्थः षष्ठ्याः एव अत्र वर्तते, मथुरायाः इव इति एव, परन्तु इव शब्दस्य योगे षष्ठ्यर्थे सप्तमी अपि भवति इति भाष्यस्य सङ्गतिः एतेन ज्ञापकेन भवति इति अस्मादेव सूत्रनिर्देशात् इव शब्दयोगे षष्ठ्यर्थे सप्तमी इति भाष्यं सङ्गच्छति। अयञ्च विचारः यद्यपि तत्र मूले नैव कृतः, तथापि अस्माभिः विचारोऽयम् अवगन्तव्यः, अवधारणीयः। व्याख्यायाम् उक्तश्चेत् यतः अग्रिमप्रकरणेषु प्रयोजनं स्यात्, अस्मिन्नेव प्रकरणे पुनः प्रयोजनं स्यात् भवतु। कथयति तर्हि षष्ठ्यर्थः चेत् अर्थः कथं, वाक्यबोधः कथम् अत्र कर्तव्यः? उदाहरणं नाम मथुरावत् इत्यस्य अर्थः कः तद् व्याख्याता अग्रे कथयन् अस्ति। मथुरासम्बन्धिप्राकारसदृशः सृघ्नस्य प्राकारः इति बोधः। नाम मथुरासम्बन्धिप्राकारः यः वर्तते तत्सदृशः सृघ्नस्यापि प्राकारः वर्तते, सृघ्नस्यापि प्राकारः वर्तते इति भावः, इति बोधः, इति अर्थस्य बोधः प्रकृते भवति इति भावः। समीचीनम्। अग्रे व्याख्याता कथयति मैत्रस्य भाव इति मूले पश्यन्तु। इदानीं तत्र तस्य इव इत्यस्मिन् अर्थे कथयन् अस्ति। उदाहरणं चैत्रस्य इव, चैत्रवत् मैत्रस्य भावः इति वृत्तम् इत्यर्थः। एवं खलु, भावः न कः पाठः, भावः अत्र पाठः दृश्यते खलु। पुस्तकान्तरे गावः इति पाठः दृश्यमानः अस्ति मया, अतः इदं तु महान् एव, अयं तु महान् एव भेदः वर्तते। तत्त्वबोधिन्यामस्य प्रयोजनं न, तत्र चर्चा न दृश्यते अस्य उदाहरणस्य। पुस्तकान्तरं पश्यन् अस्मि, तत्र चैत्रस्य इव मैत्रस्य गावः इति पाठः वर्तते, परन्तु अत्र अस्माकम् अस्मिन् पुस्तके मोतिलाल् बनारसिदासतः यः प्रकाशितं पुस्तकं तत्र वर्तते चैत्रस्य इव मैत्रस्य चैत्रस्य इव चैत्रवत् मैत्रस्य भावः इति। भावः इत्यस्य अर्थं कथयन् अस्ति, वृत्तम् इत्यर्थः। एवं खलु, नाम यथा चैत्रस्य भावः वर्तनम् अथवा वृत्तं वर्तते, तद्वद् मैत्रस्यापि वर्तते, तथा चैत्रवत् इति तत्र वतिप्रत्ययः भवति तस्य इव इत्यस्मिन् अर्थे, तत्र तस्यैव इत्यनेन। सम्यक्। तर्हि मन्ये सूत्रद्वयोः वतिप्रत्ययविधाने कः निमित्तगतः व्यत्यासः, कश्च अर्थगतव्यत्यासः इति अस्माभिः दृष्टं स्यादेव। तदधुना तत्र अग्रिमं सूत्रं वयं पठामः। अग्रिमं च सूत्रं वर्तते तदर्हम् इति। सूत्रे द्वे पदे स्तः। तत् इति प्रथमं पदं वर्तते, प्रथमाविभक्तेः एकवचनान्तं भवति। अर्हम्, अर्हम् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। तर्हि तत्र किं किम् अनुवर्तते इति द्रष्टव्यं। तेन तुल्यं क्रिया चेद्वतिः इत्यस्मात् वतिः इत्यनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमा द्वा एते च अधिकाराः सर्वेपि अत्र अनुवर्तन्ते। समीचीनम्। ततः सूत्रार्थः कर्तव्यः। व्याख्याता किं कथयति तत् पश्यन्तु। अर्हतीति अर्हम्। अर्हं नाम किं? यत् अर्हति तत् अर्हं। कुतः अयमर्थः कथमायाति कथयति पचाद्यच्, अर्थात् अग्रे कृत्सु पठिष्यामः वयं। नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः
सम्यक्। तेन सूत्रेण अत्र अच् प्रत्ययः भवति। पचादिगणे अर्ह धातुः पठ्यते, अर्हम् अचि सति अर्ह अर्ह सु अं पूर्वरूपम् अर्हम् इति प्रातिपदिकं सिद्धं भवति। कृतप्रत्ययः सः, अतः कथयति तथिति कर्मणि द्वितीयान्तम्, ओह्, प्रथमान्तं नास्ति, कर्मणि द्वितीयान्तं वर्तते सूत्रे। तर्हि पूर्वं यदुक्तं तथा न, द्वितीयान्तम् अस्ति, इदं व्याख्यातुः अनुसारं परिष्करणीयं। कथयति लब्धुं योग्यं भवति इत्यर्थात्। एतादृशः अर्थः तत्र लब्धुं योग्यं भवति इत्यर्थं पुरस्कृत्य कर्मणि द्वितीया अस्ति एषा इति भावः, तत् इति कर्मणि द्वितीया विभक्तिः भवति। कुतः? तर्हि अत्र अर्ह इति इत्यत्र अच् इति प्रत्ययः कृतप्रत्ययः अस्ति खलु, वा न वा? अतः कृद्योगलक्षणषष्ठ्याभावः भावस्तु आर्षः इति कथयति। नाम तत्र भवन्तः इदानीं कर्तृकर्मणोः कृत् इति सूत्रं स्मरन्तु, वा न वा? तत्र कर्तृकर्मणोः कृति इत्यनेन सूत्रेण कृद्योगषष्ठी खलु विधीयते, कर्तरि षष्ठी, कर्मणि षष्ठी, एवं खलु विधीयते। तर्हि प्रकृतेपि षष्ठी, यदि कर्मणि द्वितीया एषा, तर्हि कर्मणि तु द्वितीया न भवति खलु, कर्मणि तु षष्ठी विभक्तिः भवति खलु कर्तृकर्मणोः कृते। तर्हि तस्य अर्हं तस्यार्हम् इति सूत्रं कुतः न उच्यते? तदर्हम् इति कुतः उच्यते? एवं खलु। तर्हि कथमत्र द्वितीयान्तता उच्यते इति चेत् तद् कथयन्नस्ति व्याख्याता। किं कृद्योगलक्षणषष्ठ्यभावस्तु आर्षः, नाम कर्मणि षष्ठी एषा, तथापि कृद्योगषष्ठी, क्षन्तव्यः, कर्मणि द्वितीया एषा, तथापि कर्मणि द्वितीयां प्रबाध्य कृद्योगषष्ठी अत्र, नाम कर्मणि षष्ठी अत्र आर्षत्वात् न प्रवर्तते इति भावः। इति किमित्युच्यते, कर्तृकर्मणोः कृति इति सूत्रम् अस्माभिः कारकप्रकरणे सम्यक् श्रुतं चेत् एतस्याः पङ्क्तेः अवगमने क्लेश एव नास्ति। सम्यक् अग्रे कथयति वतिः इत्यनुवर्तते। सम्यक्, वतिः इत्यस्य अनुवर्तनं भवति इति भावः। तदुक्तमेव पूर्वमपि। सूत्रार्थं कथयन्नस्ति, द्वितीयान्तात् अर्हति इत्यर्थे वतिः स्यादित्यर्थः इति। एवं किल, द्वितीयान्तात् शब्दात् अर्हति इत्यस्मिन् अर्थे तत्र वतिप्रत्ययः भवति इति भावः। सम्यक् उदाह्रियते। किं कथयति इति चेत् अग्रे पश्यामः। विधिम् अर्हति इति, मूले पश्यन्तु, विधिम् अर्हति इति विधिवत् पूज्यते इति कथयति। विधिं लब्धुं योग्यं भवति इत्यर्थः। तर्हि विधिशब्दात् वतिप्रत्ययः विधिवत् अव्ययं भवति, तत् विधिवत् पूज्यते इति कथयति अग्रे। हरिरिति शेषः, हरिः नाम ईश्वरः। कथयति इतोपि स्फुटीकुर्वन्नस्ति उदाहरणस्य अर्थं। विधिं लब्धुं, तत्र अनुस्वारः स्थापनीयः, मम पुस्तके अनुस्वारः लुप्तः। विधिं लब्धुं योग्यं हरिपूजनम् इत्यर्थः। विधिं लब्धुं योग्यम् इदं हरिपूजनं वर्तते इति भावः। समीचीनं। कथयति विहितं प्रकारम् अनतिक्रान्तम् इति यावत् इतोपि स्पष्टतां कुर्वन् अस्ति। नाम अस्य पूजनस्य यः प्रकारः विहितः वर्तते तत् अनतिक्राम्य इदं पूजनं प्रवर्तते, हरेः पूजनम् इति भावः इति यावत्। नाम अयम् अर्थः अत्र इतोपि स्फुटतया अवगन्तव्यः इति भावः। सम्यक्। अग्रे किं कथयति व्याख्याता, मण्डूकप्लुत्येति। मूले पश्यन्तु, क्रियाग्रहणं मण्डूकप्लुत्या अनुवर्तते इति।
इति कथयति। पूर्वसूत्रे अननुवृत्तेरिति भावः। नाम साक्षात् इतः प्राक्तनं सूत्रं पठितं खलु, तत्र तस्येव ततः प्राक्तनं सूत्रं पठितं खलु, तेन तुल्यं क्रिया चेद्वतिः। तर्हि तत्र तस्येव इत्यत्र तु क्रियाग्रहणं नास्ति, न भवति इति उक्तं, तस्य अनुवर्तनं न भवति इति उक्तं खलु। परन्तु एतत् सूत्रं प्रति ततः मण्डूकवत् कूर्दनं कृत्वा तत्पदम् अथवा क्रियाग्रहणम् अत्र लभ्यते अथवा आगच्छति। एवं किल। तेन किं कथयति मूले, तेनेह न राजानम् अर्हति छत्रम्। अत्र राजानम् अर्हति छत्रम् इति वर्तते। तर्हि क्रियाग्रहणसामर्थ्यात् प्रकृते वत् प्रत्ययः न भवति। प्रकृते क्रियायाः समुदायाभावात् वत् प्रत्ययः न भवति, वति प्रत्ययः न भवति इति। तद् इतोपि सूक्ष्मतया अथवा सरलतया अस्माभिः एवम् अवगन्तव्यम्। अत्र किञ्चित् भाष्यस्यापि विचारमादाय अस्माभिः तत्र चिन्तनीयं भवति। तत्र भाष्ये उक्तं यत् राजवत् इत्यादिषु सादृश्यस्य अभावः भवति, एवं खलु, यदा क्रियायाः अनुवर्तनम् अत्र क्रियते। अतः तत्र तेन तुल्यं क्रिया चेद्वतिः इत्यनेन वतिप्रत्ययः न भवति, एवं किल। तत्र राजवत् पालनम् इति यदि कथयामः तर्हि तस्य अयम् अर्थः न यत् राज्ञः यथा पालनं तद्वद् अन्यस्यापि कस्यचित् जनस्य, परन्तु राज्ञे या उचिता समुचिता क्रिया भवति, एतादृशे अर्थे तत्र वत् प्रत्ययः वतिप्रत्ययः अवगन्तव्यः इति तत्र भेदः भवति। प्रकृते तु पश्यन्तु, यदि क्रियायाः ग्रहणम् अत्र क्रियते क्व तदर्हम्, समीचीनं। परन्तु गतसूत्रात् तुल्य इत्यस्यापि अनुवर्तनं नास्ति, तदपि बुद्धौ अत्र स्थापनीयं। यतः सूत्रस्य अर्थः कः कृतः वर्तते तत्र अवधानं कर्तव्यम्। द्वितीयान्तात् अर्हति इत्यर्थे वतिः स्यादित्यर्थः इति। वा न वा? तर्हि विधिम् अर्हति इति विधिवत् पूज्यते इति। तर्हि राजानम् अर्हति इति राजवत् तच्छत्रम् इति न भवति। विधिवत् पूज्यते तत् सत्यं, विधिम् अर्हति सः इति कृत्वा, परन्तु राजानम् अर्हति छत्रं तर्हि तत्र का क्रिया? नाम अर्हति तु भिन्न, अर्हति तु अत्र अर्थः अस्ति एव, तदर्हति इत्यस्मात् अर्हति, तदर्हम् इत्यस्मात् अर्हति इति अर्थः लभ्यते एव। परन्तु यथा उपरि उक्तं खलु, विधिम् अर्हति इति विधिवत् पूज्यते, तर्हि राजानम् अर्हति छत्रं तत्र पूज्यते इति वत् का अन्या क्रिया अध्याहर्तव्या? सङ्गतिरेव न भवति, योग्यता इव न जायते। अतः क्रियाग्रहणसामर्थ्यात् राजानम् अर्हति इत्यादिषु वत् प्रत्ययः न भवति इति किञ्चित् प्रत्युदाहरणमिदं वक्रम् अस्ति। तथापि सूक्ष्मतया पश्यामः चेत् विधिम् अर्हति इति विधिवत् पूज्यते, राजानम् अर्हति छत्रम् इत्यनयोः अर्थगतः व्यत्यासः भवति। अतः राजानम् अर्हति छत्रम् इत्यादिषु अपि राजवत् इत्यादि वतिप्रत्ययः यथा न स्यात्, राजवत् छत्रम् इति एतादृश अनिष्टः प्रयोगः न स्यात्, तदर्थं प्रकृते क्रियाग्रहणं मण्डूकप्लुत गत्या अनुवर्तते इति भावः अस्य दलप्रयोजनस्य अथवा अस्य क्रियाग्रहणस्य, एवं किल। ततः अस्मिन् सूत्रे एतावानेव विशेषः। अग्रिमं सूत्रम् अधुना पश्यामः। अग्रिमं च सूत्रं भवति एवम्।
तस्य भावस्त्वतलौ इति। तस्य इति षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तं पदं भवति। भावः, भावः इति प्रथमान्तं भवति। त्वतलौ, त्वतलौ इति अपि प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। भावकर्मार्थः खलु, भावकर्मार्थप्रकरणं खलु इदं वर्तते। अतः इदानीं तयोः अर्थयोः साक्षात् यः अर्थः उक्तः अधुना भावार्थः, सः अधुना अत्र उपस्थितः वर्तते। सम्यक्। तत्र त्वश्च तल्च त्वतलौ इतरेतरयोगद्वन्द्वौ समासः भवति। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते अधिकाराः अनुवर्तन्ते। सम्यक्। अग्रे कथयति। षष्ठ्यन्तात् नाम सूत्रार्थं कथयन्नस्ति। षष्ठ्यन्तात् भावः इत्यर्थे त्वतलौ स्तः इत्यर्थः। एवं किल। कथयति भावशब्दस्य अभिप्रायादावपि वृत्तेराह। पूर्वमुक्तं नाम सूत्रार्थः कः उक्तः। षष्ठ्यन्तात् भावः इत्यर्थे त्वतलौ स्तः इति अर्थः, इति सूत्रस्य अर्थः। अग्रे कथयन्नस्ति भावशब्दस्य अभिप्रायादावपि, अभिप्रायादौ अपि वृत्तेः आह। नाम भावशब्दस्य अर्थं कथयन्नस्ति। प्रकृतिजन्यबोधे प्रकारो भावः इति। नाम भावशब्दस्य अभिप्रायादौ अपि वृत्तेः, कस्य वृत्तेः? भावशब्दस्य, भावशब्दः अत्र भावशब्दस्य अभिप्रायादौ अपि वर्तते इति। तच्च भावशब्दस्य व्याख्यानं कुर्वन् कथयन्नस्ति। नाम को नाम भावः कथयति। मूले पश्यन्तु, प्रकृतिजन्यबोधे प्रकारो भावः इति। अस्य सामान्यमर्थम् एवम् अवगच्छन्तु। प्रकृत्या जन्यते यः बोधः, तादृश प्रकृतिजन्यबोधे प्रकारः यः भवति सः भावः इत्युच्यते। एतस्य अग्रे व्याख्यानं कुर्वन्नस्ति व्याख्याता। पश्यन्तु। त्वतल् प्रत्ययौ यतः उत्पत्स्येते, एवं खलु। त्वप्रत्ययाय काचित् प्रकृतिः खलु अपेक्षिता। सुबन्तमपेक्षितं भवति, परन्तु सुबन्तस्यापि प्रकृतिरेव खलु भवति। तल्प्रत्ययः अपि यतः उत्पत्स्यते नाम उत्पन्नः भविष्यति, तदर्थमपि काचित् प्रकृतिः अपेक्षिता एव खलु। सा प्रकृतिः विवक्षिता तत्र मूले। प्रकृतिजन्यबोधे प्रकारो भावः, प्रकृतिः नाम सा तादृशी प्रकृतिः, एवं खलु। कथयति त्वतल् प्रत्ययौ यतः उत्पत्स्येते तस्मात् प्रकृतिभूतशब्दात्, एवं खलु। तादृशप्रकृतिभूतशब्दात् व्यक्तिबोधे जायमाने, नाम कस्याश्चित् व्यक्तेः बोधः तत्र जायमानः स्यात्, जायमाने यज्जात्यादिकं विशेषणतया भासते। प्रकारः भावः इत्युक्तं खलु, नाम जात्यादिकं यद् विशेषणतया भासते तद्व्यक्तिविशेषणं भावशब्देन विवक्षितम् इत्यर्थः। तादृशविभक्ति व्यक्तिविशेषणमेव भावशब्देन विवक्षितम् अस्ति प्रकृतसूत्रे। इदं तु लक्षणम् उक्तं, नाम भावशब्दस्य व्याख्याता उक्ता। इदानीं भावशब्दस्य यदिदं लक्षणम् अत्र ज्ञातं तद् अग्रे यद् उदाहरणं प्रस्तूयमानमस्ति तत्र तस्य सङ्गतिः कर्तव्या, सङ्गतिं कुर्वन् च वर्तते व्याख्याता। कथयति यथा गोशब्दाद्धि व्यक्तिबोधे जायमाने, गोशब्दात् व्यक्तिबोधः जायते खलु, गोत्वं विशेषणत्वेन भासते, एवं किल। गोत्वं नाम तद्गतजातिः, तद्व्यक्तिगतजातिः। गोशब्द गौं कां दृष्ट्वा काचित् व्यक्तिः पुरतः आगच्छति खलु, शासनादिमत्वं तस्यां सर्वं
तस्य आकृतिविशेषः। कथयति जायमाने गोत्वं विशेषणत्वेन भासते। नाम गोत्वं नाम तद्गतजातिः विशेषणत्वेन नाम प्राधान्येन भासते। सम्यक्। गोशब्दस्य गोत्ववतीषु व्यक्तिषु, नाम गोशब्दः यः वर्तते तस्य गोत्ववतीषु व्यक्तिषु गोत्वं च शक्तिग्रहात् इति। नाम गोशब्दस्य यद् गोत्वं वर्तते, क्षन्तव्य, गोशब्दस्य गोत्ववतीषु व्यक्तिषु गोत्वे च शक्तिग्रहात्, गोशब्दस्य गोत्ववतीषु व्यक्तिषु गोत्वे च शक्तिग्रहात् किं भवति? गत नाम अर्धविरामात् पूर्वं यः सिद्धान्तः उक्तः तेन सिद्धान्तेन अस्य सम्बन्धः वर्तते। किमुक्तं पूर्वं? गोशब्दाद्धिव्यक्तिबोधे, नाम गोशब्दात् या गोशब्दश्रवणेन अथवा गां दृष्ट्वा वा अथवा साक्षात् शब्दविषयचिन्ता अत्र अस्ति, अतः गोशब्दश्रवणेन यः व्यक्तिबोधः जायते अथवा व्यक्तिबोधे जायमाने गोत्वं विशेषणत्वेन भासते। नाम गोत्वं यद् वर्तते तद् मुख्यतया भासते। कथयति कुतः भासते तद् कथयनस्ति। गोशब्दस्य गोत्ववतीषु व्यक्तिषु, नाम गोशब्दः यः वर्तते तस्य गोत्ववत्यः याः व्यक्तयः नाम आकृतयः याः वर्तन्ते तासु गोत्वे च शक्तिग्रहः, अपि गोत्वे च शक्तिग्रहः वर्तते। शक्तिग्रहः नाम शब्दगतशक्तिविशेषः येन शब्दस्य अर्थः ज्ञातः भवति इति। तद्ग्रहणात्, शक्तिग्रहणात्। एवं खलु। कथयति न हि गोत्वं विहाय गोव्यक्तिषु गोशब्दस्य शक्तिग्रहः सम्भवति। कथयति न हि गोत्वं विहाय, यदि गोत्वमेव नास्ति वा न वा, तद्गता जातिरेव यदि नास्ति, कथयति गोव्यक्तिषु नाम गवाकृतिषु गोशब्दस्य शक्तिग्रहः सम्भवति। नाम गोत्वं विहाय गोशब्दस्य शक्तिग्रहः नाम गोशब्दस्य अर्थ प्रकटनम् अथवा अर्थबोधः न भवितुम् अर्हति, न सम्भवति। कथयति अतीतानागतानां वर्तमानानाम्, अतीत अनागताः ये वर्तन्ते तेषाम्, अतीताः अनागताः च वर्तमानानां च अनन्तत्वेन, तेषां तु अनन्तत्वं वर्तते, युगपद् उपस्थित्य सम्भवात्, नाम युगपत् तेषाम् उपस्थितिः न सम्भवति इति। एवं खलु। अग्रे कथयति गोशब्दात् प्राणिवत् पशुत्वादिरूपेणापि गोव्यक्तिप्रतीत्यापत्तेश्च इति। तत्र न हि इत्यतः पक्षः आरब्धः वर्तते, तस्य समाधानमत्र इदम् उच्यमानं वर्तते। गोशब्दात् प्राणिवत् पशुत्वादिरूपेणापि, तत्र गोशब्दः यदि उच्चार्यते तदा अन्येषु प्राणिषु यथा पशुत्वं वर्तते तद्रूपेण गोव्यक्तिप्रतीत्यापत्तेश्च, नाम गोव्यक्तेः प्रतीतेः आपत्तिः भवति। तस्मात् गोत्वं विहाय गोव्यक्तिषु गोशब्दस्य शक्तिग्रहः सम्भवति न सम्भवति इति उच्यते। अर्थात् अभिप्रायः एषः, गोत्वम् अपेक्षितमेव, तद्गतजातित्वस्य अपेक्षा वर्तते एव इति। एवं खलु। अग्रे कथयति ततश्च सर्वासु गोव्यक्तिषु अनुगतं तदतिरिक्तव्यक्तिभ्यः व्यावृत्तम्, इदानीं मुख्यः अंशः उच्यमानः अस्ति, अत्र अवगन्तव्यम् अस्ति मुख्यतया। किं? सर्वासु गोव्यक्तिषु अनुगतं नाम सर्वासु अपि गोव्यक्तिषु यद्भवति तदितरव्यक्तिभ्यः व्यावृत्तं, नाम तस्मात् इतर नाम गोतः इतरव्यक्तयः याः वर्तन्ते, आकृतयः याः वर्तन्ते, ततः व्यावृत्तं नाम ततः निवर्तितं कश्चित् धर्मविशेषं शक्त्यावच्छेदकं, नाम कञ्चित् धर्मविशेषं शक्त्यावच्छेदकं पुरस्कृत्य गोशब्दः प्रवर्तते सिद्धान्तः, गोशब्दः प्रवृत्तः भवति इति कश्चन सिद्धान्तः, नाम गोशब्दस्य अर्थः ज्ञातः भवति। एवं खलु। कथयति एवं घटादिशब्दे अपि घटत्वादि तत्तद्धर्मं पुरस्कृत्य प्रवर्तन्ते। आदिशब्देन अन्येपि शब्दाः ग्राह्याः। घट
घटत्वाद् इत्यत्रापि आदिशब्देन अन्येपि धर्माः ग्राह्याः। यथा घटे घटत्वं, गविगोत्वं प्रवर्तन्ते इति। अन्ते कथयति सिद्धान्ततया तदिदं शब्दप्रवृत्तिनिमित्तं भावशब्देन विवक्षितमिति भाष्यकैयटयोः स्थितं। शब्दप्रवृत्तिनिमित्तमेव प्रकृते भावशब्देन विवक्षितं वर्तते। शब्दस्य प्रवृत्तिनिमित्तं यद् भवति, यदा गवि यत् गोत्वं वर्तते, घटे यत् घटत्वं वर्तते, तदेव प्रकृते भावशब्देन विवक्षितं वर्तते इति भावः। समीचीनम्। अतः अत्र प्रकृतिजन्यबोधे प्रकारः भावः, एवं खलु? तस्य उदाहरणस्य यापि प्रकृतिः भवति ततः उत्पद्यते यः बोधः अर्थात् ज्ञानं, तस्मिन् विशेषणतया प्रतीतिः भवति यस्य, सः एव अत्र विशेषणतया नाम मुख्यतया सः एव अत्र भावः उच्यते। यथा गो इति प्रकृतिः वर्तते, तत्र गवि यद् गोत्वं भवति तदेव भावः वर्तते। गोत्वं किं? शासनादिमत्वं गोत्वं खलु। घटे घटत्वं किं? कम्बुग्रीवादिमत्वं घटत्वं खलु, एवं खलु? तदेव प्रकृते गोत्वम् इत्युच्यते, तदेव प्रकृते भावः इत्युच्यते इति भावः। तत्र गोत्वविशिष्टः गौः इति कथयामः यदि, तर्हि गवी गोत्वं यद् वर्तते तत् विशेषणतया प्रतीयते, नाम प्राधान्येन प्रतीयते, तदेव भावः अस्ति। अतः उक्तमेव साक्षात्, नाम प्रवृत्तिनिमित्तकत्वं, नाम शब्दस्य प्रवृत्तिनिमित्तकत्वं यद्भवति, गो इति शब्दस्य प्रवृत्तिनिमित्तकत्वं किं भवति? तद् कथं गोत्वं प्रवृत्तिनिमित्तकत्वं भवति। घटे घटस्य प्रवृत्तिनिमित्तकत्वं किं भवति? घटत्वं प्रवृत्तिनिमित्तकत्वं भवति। स एव प्रकृते भावः वर्तते। अन्यत् भवन्तः उदाहरणेषु इतोपि विषयम् एतं स्फुटीकरिष्यन्ति एव, अतः अग्रेपि द्रक्ष्यते एव। समीचीनम्। एवं रीत्या भाष्यकैयटयोः स्थितं वर्तते इति कथयन् अस्ति व्याख्याता। अग्रे उदाहरणाभिमुखः अस्ति अधुना व्याख्याता अपि कथयति। गोर्भाव इति मूले पश्यन्तु। गोर्भावः गोत्वं गोता इति कथयति। गोशब्दस्य प्रवृत्तिनिमित्तकम् इति बोधः इति। तर्हि गोशब्दात् त्वप्रत्ययः भवति गोत्व। गोत्व इत्यस्मात् सुप्रत्ययः, तस्य अमादेशः पूर्वरूपं गोत्वम् इति रूपं सिद्धं भवति। सम्यक्। तल् प्रत्ययः भवति पक्षे गो तल्, तलः त अवशिष्यते, गोत गोत टाप्, गोत आ गोता इति सिद्धं भवति। सम्यक्। एवं किल। ततः कथयति तत्र लिङ्गानुशासनस्य एकं सूत्रं वर्तते। किं? त्वान्तं क्लीबम्। एकमितोपि सूत्रं वर्तते। किं? तलन्तं स्त्रियां। कथयति लिङ्गानुशासनसूत्रसिद्धम् इदं। नाम गोत्वम् इति नपुंसकलिङ्गतया एव कुतः व्यवहारः कृतः इति चेत् लिङ्गानुशासने, पाणिनेः लिङ्गानुशासने तथा उच्यते। समीचीनम्। त्वप्रत्ययान्ताः शब्दाः नपुंसकलिङ्गे एव व्यवहर्तव्याः। त्वान्तं क्लीबं लिङ्गानुशासनं च तत्र सूत्रकारेण ग्रन्थः रचितः एव अस्ति पाणिनिना आचार्येण। ततः तलन्तं स्त्रियां, तल् प्रत्ययान्ताः शब्दाः सर्वदापि स्त्रियामेव भवन्ति। स्त्रियां तर्हि तत्र कः प्रत्ययः इति चेत् अदन्तत्वात् टाप्, गोता इति सिद्धं भवति। सम्यक्। इति एतावान् विशेषः तस्य भावस्त्वतलौ इति सूत्रगतः भवति। सम्यक्। अत्र भावशब्दः सुष्ठु बुद्धौ स्थापनीयः। यथा अग्रे अग्रे भावशब्दविषये विस्तरेण तत्र चर्चा भविष्यति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं।
आचत्वात् इति। तत्र आ इति प्रथमं पदम् अव्ययपदं भवति, च इति द्वितीयमपि अव्ययपदं भवति। त्वात् इति त्व इत्यस्य पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। सम्यक्। तत्र तस्य भावस्त्वतलौ इति समग्रमपि सूत्रम् आगच्छति। ततः आ इति यद् अव्ययं वर्तते किल, तदव्ययं मर्यादायामस्ति इति वक्ष्यते अग्रे व्याख्यात्र। ततः पूर्वं कथयन् अस्ति त्वतलौ इत्यनुवर्तते, तदुक्तमेव। आङ् मर्यादायाम् एवं किल। तेन विना मर्यादा, तेन सह इति अभिविधिः इति वयं पुनः पुनः आरम्भात् शृण्वन्तः एव स्मः। कथयति तदाह नाम सूत्रार्थं कथयति। ब्राह्मणस्त्व इत्यतः प्रागिति नाम अधिकारः अस्ति, एषः अधिकारसूत्रमिदं वर्तते। एवं किल। मूले पश्यन्तु, ब्राह्मणस्त्वः इति न ब्रह्मणस्त्वः इत्यतः प्राक् त्वतलावधिक्रियेते इति। ब्रह्मणस्त्वः पश्यन्तु, आचत्वात् इति सूत्रं कथितं सूत्रं पञ्चमाध्यायस्य प्रथमपादस्य 20-तमं सूत्रं वर्तते। एवं किल। ब्रह्मणस्त्वः इति सूत्रम् अस्यैव पादस्य 36-तमं सूत्रं वर्तते। एवं किल। अतः इत्यतः प्राक् तस्मात् पूर्वं त्वतलोः अधिकारः वर्तते। त्वतलौ प्राक् त्वतलौ अधिक्रिया नाम त्वतलौ अत्र इत्यनयोः अधिकारः भवति। समीचीनम्। व्याख्यात्रा तत्र उच्यमानं वर्तते, ननु तस्य भावस्त्वतलौ इत्यतः त्वतलोः उत्तरसूत्रेषु अनुवृत्त्या एव सिद्धेः अधिकारोऽयं व्यर्थः। एवं खलु। तस्य भावस्त्वतलौ इत्यतः त्वतलोः एव अनुवर्तनम् अग्रिमसूत्रेषु भवितुम् अर्हति खलु। ब्रह्मणस्त्वः इत्यतः पूर्वं किमर्थं पृथक्तया आचत्वात् इति अधिकारः कर्तव्यः इति चेत् तत्र कथयति किम् अपवादैरिति। तत्र मूले पश्यन्तु, अपवादैः सह समावेशार्थम्। एवं किल। नाम अयम् अधिकारः त्वतलोः अपवादैः सह समावेशः भवतु तदर्थम् आरब्धः वर्तते इति भावः। सम्यक्। तर्हि कैः अपवादैः सह के ते अपवादाः अग्रे पठनीयाः सन्ति। तत्र कथयति पृथ्वादिभ्यः इमिनिज्वा इत्यादि विहितैः इमिनिजादिभिः अपवादैः समुच्चयार्थमित्यर्थः। नाम त्वप्रत्ययः अपि भविष्यति तस्मात् प्रातिपदिकात्, तल्लपि भविष्यति, पुनः इमनिच् इत्यादयः अग्रे ये वक्ष्यन्ते तेपि भविष्यन्ति। आदिशब्देन तत्र अन्येपि वक्ष्यन्ते अग्रे, तेपि भविष्यन्ति इति। कथयति सति त्वेतस्मिन् अधिकारसूत्रे असति त्वेतस्मिन् अधिकारसूत्रे, नाम यदि इदम् अधिकारसूत्रमेव न स्यात् तर्हि तु उत्तरत्र नाम ततः अग्रे इम्निजादिविधिषु त्वतलोः अनुपस्थितिः स्यात्। तर्हि त्वतलौ सर्वथा प्रबाध्य एव इमनिज् इत्यादयः प्रवर्तेरन् वा न वा इति अत्र कश्चन विशेषः उच्यमानः वर्तते। अस्मिन् विषये द्वित्राः पङ्क्तयः अस्य विचारसम्बद्धाः अन्याः अपि पङ्क्तयः सन्ति अग्रे। ताः अपि पङ्क्तयः एतत् सूत्रगतः विचारः च सर्वोऽपि अस्माभिः अग्रे पठिष्यते। तदिदं सर्वं वयम् इतः अग्रे अग्रिमपाठे पठिष्यामः। अस्य पाठस्य तु अत्रैव वयम् उपसंहरणं कुर्मः। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु
भावकर्मार्थप्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।